सत्कर्ता सत्कृतः साधुर्जन्मरुनारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्युतिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिरसिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधरप्रकाशात्मा प्रतापनः रुद्रस्रष्टाक्षरो मन्त्रश्चन्द्रांशो भास्करद्युतिः अमृतांशुर्भवो भानो शशबिन्दुः औषधम् जगदस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिवृद्धिरावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपः